आगे जय जगन्नाथ सामना को आसू मैंने कौटे हरि बोला हरि हरि बोला हरि हरि बोला हरि बोला हरि हरि बोला हरि हरि बोला अथो पंचदशोऽध्यायः श्री पुरुषोत्तम योग श्री भगवानुवाच ऊर्ध्वमूलमधस्ताखमस्मथं प्राहुरव्ययम् छन्दांसि यश्च पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसुता तस्य शाखा गुणा प्रवृत्तांस यः प्रबालः अधश्च मूलाननुसन्ततानि कर्मानुबन्धेन मनुष्यलोके नरोपमस्मे हदथोपलभ्यते नन्तो न चातीन तु सम्प्रतिष्ठा अस्मत्थमेनं शुभिरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमागिताभ्यं यस्मिन् गतानानि वर्तन्ते भूयः निर्माणमोहाजितसङ्गदोषाद्यात्मनित्याभिनिवृत्तः शरीरं यदवाप्नोति यच्छ्वापजो आत्मतीर्वैतानि सञ्जातिर्वायुगन्धादिकं गतं तेजो हरि बोला हरि हरि बोला हरि हरि बोला कृष्णामीचौषधि शर्वास्वमूतवार्षात्मकः अहं वैश्वानरो प्राणिनं देहमाश्रितः प्राणपानः शर्वश्च चाहं हृदि सन्निविष्टो मतस्मदिज्ञानपमोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृतवेदविदेद चाहं द्वावैमं पुरुषो लोके क्षरश्चाक्षर एव च क्षरशर्वाणि भूतानि तस्थोऽक्षर उच्यते उत्तमः पुरुषस्तनया परमात्मेतु ध्यातः जो लोकोत्रयमाविश्य विभक्तामय ईश्वरः यस्मात्करमतीतोऽहमक्षरात् विचुत्तमा अतस्ते लोकवेदैकम् यो मामेवमसङ्गूढो जानाति पुरुषोत्तममिदमुक्तो मया नघ एतदवद्भ्या बुद्धिभाय नमो नमः।